हरि ओं नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्ष्यायाः 42तमं दिनम्। अत्र अग्रे वयं सूत्रद्वयं स्वीकुर्मः। झयोहोण्यतरस्यां तथा षष्ठोटि एवं सूत्रद्वयं वयं पठामः। तत्र प्रथमं सूत्रं झयोहोण्यतरस्याम् इत्यत्र पदत्रयं झयः हाः अन्यतरस्यां। झयः नाम झै वर्णात् परम्। अत्र झै प्रत्याहारे वर्गप्रथमाः द्वितीयाः तृतीयाः चतुर्थाः सन्ति। वर्गीयव्यञ्जनेषु अनुनासिकव्यञ्जनानि विहाय अन्यानि व्यञ्जनानि भवन्ति। अत्र पुनः अह इत्यत्र हकारस्य स्थाने इति अर्थः भवति। अत्र षष्ठी एकवचनमिति कारणेन तत्र स्थानी भवति। झयः इत्यनेन तत्र पञ्चमे अस्ति, अतः पूर्वनिमित्तं भवति। पुनः पूर्वस्य इति अनुवर्तते, तेन पूर्वसवर्णः इति स्वीक्रियते। अतः किं पुनः अन्यतरस्याम् इत्यनेन तत्र विकल्पेन एतत् कार्यं भवति इति ज्ञायते। अतः किं ज्ञायते, यत्र यत्र हकारः झै वर्णात् परं भवति तर्हि तस्य हकारस्य पूर्वसवर्णादेशः विकल्पेन भवति इति सूत्रार्थः। झै वर्णः ततः परं हकारः यदि तथा भवति तदानीं पूर्वसवर्णादेशः हकारस्य स्थाने भवति इति ज्ञेयम्। इदानीं एषा स्थितिः पदान्ते एव भवति। अतः झै वर्णः ततः परं हकारः इत्येवं एकस्मिन् पदे न भवति। पदान्ते झै वर्णः ततः परं हकारः द्वितीयपदारम्भे हकारः भवितुम् अर्हति। यदि पदान्ते झै वर्णः इति स्वीकुर्मः चेत् तदानीं झलां जशोन्ते इत्यनेन नित्यं तत्र जश्त्वं भवति। अतः यद्यपि झै वर्णे वर्गप्रथमाः द्वितीयाः तृतीयाः चतुर्थाः गृह्यन्ते, तथापि झलां जशोन्ते जष्टुवे कृते तत्र वर्गतृतीयः एव तत्र वर्णः भवितुम् अर्हति। अतः वर्गतृतीयः वर्णः ततः परं हकारः एवमेव तत्र भवति। यदि एतादृशं भवति तर्हि तत्तुल्यः सवर्णः वर्णः हकारस्य स्थाने भवति। इदानीं तृतीयवर्णः उदाहरणार्थं कख गघ इति स्वीकुर्मः चेत् तत्र तृतीयः वर्गतृतीयः कः गकारः मृदुव्यञ्जन अल्पप्राण गकारः भवति। तत्तुल्यः कश्चन सवर्णः तत्र हकारस्य स्थाने भवति इति चेत् तत्र चत्वारः वर्णाः सन्ति। ककारः ककारः गकारः घकारः। यथा उदस्तात् स्तम्भोः पूर्वस्य इत्यत्र प्रयत्नसादृश्यं दृष्ट्वा तत्र सवर्णः चितः, तथा अत्रापि पश्यामः चेत् ककारस्य चत्वारः वर्णाः। तत्र चतुर्थः वर्गचतुर्थः वर्णः गकारः यः अस्ति सः वर्णः तस्य वर्णस्य प्रयत्नः हकारेण सह तुल्यः वर्तते। अतः गकारः अपि महाप्राणः हकारः अपि महाप्राणः। पुनः संवारनादघोषाः तुल्याः सन्ति। अतः हकारेण सह वर्गीयव्यञ्जनानि कानि तुल्यानि भवन्ति चेत् वर्गचतुर्थाः एव तत्र तुल्याः भवन्ति। अतः यदि कवर्गीयः गकारः अथवा वर्गतृतीयः एव झै वर्णे भवति इति ज्ञातम्। अतः यदि गकारः भवति चेत् हकारस्य स्थाने गकारः, जकारः भवति चेत् हकारस्य स्थाने झकारः, डकारः भवति चेत् हकारस्य स्थाने ढकारः, एवं धकारः भकारः अपि तत्र हकारस्य स्थाने भवति। इदानीं स्पष्टमिति मन्ये। अतः पूर्वसवर्णः के भवन्ति? गकारः, गकारः, झकारः, ढकारः, धकारः, भकारः, एवं एते वर्णाः एव हकारस्य स्थाने भवन्ति। इदानीं साक्षात् उदाहरणानि पश्यामः। अत्र वाक् हरिः, अत्र पुनः
पदान्तजष्टुवं भवति वाग् हरिः यद्यपि तत्र वर्गप्रथमः भवति झैवर्णः भवति परन्तु पदान्तजष्टुवेन तत्र गकारादेशः अवश्यं भवति तेन वाग् हरिः इति रूपं ततः परं पूर्वसवर्णादेशः भवति तत्र अत्र गकारः स्थापनीयः अस्ति अत्र चर्तुः न भवति अत्र वाग् प्लस् हरिः इत्यत्र हकारस्य स्थाने गकारः भवति तेन वाग् हरि इति एकं रूपं पुनः पूर्वसवर्णे कृते वाग्घरिः इति एकं रूपम् एवं रूपद्वयं भवति अत्र मध्ये चर्तुः न भवति वाग् इत्येव भवति गकारः एव भवति टङ्कनदोषः एतदेकम् उदाहरणम् अत्र अन्यदपि एकं वक्तुम् इष्टवान् अहं अहं दृष्टवान् अत्र अस्मिन् क्रमे कश्चन दोषः पूर्वं मया कृतः आसीत् अत्र प्रथमं परसवर्णः भवति ततः परमेव पूर्वसवर्णः भवति वस्तुतः क्रमे परन्तु पूर्वत्र सर्वत्र मया प्रथमं पूर्वसवर्णः ततः परं परसवर्णः इत्येवं लिखितम् आसीत् तत्र किञ्चित् परिवर्तयन्तु अतः एतावत्पर्यन्तं तत्र समस्या नासीत् यतः परसवर्णः वा पूर्वसवर्णः अस्माभिः न अधीतः अतः तत्र समस्या नासीत् इदानीं परसवर्णानाम् अध्ययनं भवति तेन किञ्चित् सूक्ष्मतया पश्यामः चेत् तत्र ज्ञायते तत्र दोषः अस्ति इति अतः किञ्चित् तत्र परिवर्तयन्तु प्रथमं परसवर्णादेशः ततः परमेव पूर्वसवर्णादेशः अष्टाध्यायीक्रमेण तद् एकवारं परिशीलयन्तु अस्तु अतः वाग्हरिः तथा वाग्घरिः इति रूपद्वयं भवति अनन्तरं द्वितीयम् उदाहरणम् अच् हलौ इत्यत्रापि अच् इत्यत्र वर्गप्रथमः पदान्तजष्टुवे कृते वर्गतृतीयः अज् हलौ इति पुनः पूर्वसवर्णादेशे कृते जकारस्य तत्तुल्यः सवर्णः महाप्राण वर्गीयव्यञ्जनं हकारस्य स्थाने भवति झकारः अतः अज् झलौ इति रूपम् अतः हज् हलौ अज् झलौ एवं रूपद्वयं भवति अनन्तरं मधुलिड् हसति अत्र मधुलिह् इति हकारान्तशब्दः तस्य प्रथमा एकवचनान्तं रूपं मधुलिड् इति भवति अत्र पदान्तजष्टु मधुलिड् इति तृतीयः डकारः भवति ततः परं डकारस्य सवर्णः महाप्राणढकारः भवति सः ढकारः हकारस्य स्थाने भवति तेन मधुलिड् धसति इति एकं रूपं विकल्पेन अत्र पूर्वसवर्णे अकृते तु मधुलिड् हसति इति रूपम् एवं रूपद्वयं तत्र भवति अग्रिमम् उदाहरणं तद् हितम् अत्र पुनः तद् हितम् इति पदान्तजष्टुवं भवति ततः परं हकारस्य स्थाने पूर्ववर्णस्य दकारस्य सदृशः सवर्णः महाप्राणधकारः भवति अतः तद् हितम् इति एकं रूपं सवर्णे अकृते इत्युक्ते पूर्वसवर्णे अकृते तद् हितम् इति एकं रूपं तद्धितम् इति एकं रूपम् अतः तद्धितप्रत्ययः इति यदि वयं वदामः तत् एतादृशमेव तद्रूपं निर्मितम् अतः तत्र तद्हितं तद्हितप्रत्ययः इत्यपि वक्तुं शक्नुमः वस्तुतः अस्तु अग्रिमम् अन्तिमम् उदाहरणम् अस्मिन् प्रसङ्गे अत्र त्रिष्टुप्हि इति शब्दरूपं तत्र पदान्तजष्टुवं भवति त्रिष्टुप्हि पुनः तत्र हकारस्य स्थाने पूर्ववर्णसदृशः वर्णः महाप्राणभकारः हकारस्य स्थाने भवति अतः रूपद्वयं भवति त्रिष्टुप्हि त्रिष्टुप्हि एवं रूपद्वयं तत्र भवति अस्तु अत्र एतावन्तेव उदाहरणानि अत्र दृश्यन्ते परन्तु अन्यानि यत्र यत्र हकारः पदान्ते भवति झ वर्गतृतीयात् परं तत्र एकवारम् अस्य नियमस्य प्रसक्तिः अस्ति वा इति द्रष्टव्यम् अत्र माहेश्वरसूत्रेषु झबै अस्ति कपै अस्ति अत्र झबै इति प्रथम यकारं वा अन्तिम यकारं वा तादृश अत्र कोऽपि सन्दिग्धः न भवति वा
अत्र जभै इत्यत्र यकारः नास्ति, ञकारः खलु? ओ ञकारः वा महोदय? आम्, कपै झभै तत्र ञकारं वा यकारं वा महोदय? भवानेव वदतु। ञकारः भवति, एकवारं पश्यतु। चवर्गस्य अनुनासिकर्षणं वा तद् ञकारं वा? ञकारः, आम्। ओ क्षम्यतां। एकं स्मर्तव्यम्, अत्र क्षम्यतां, माहेश्वरसूत्रेषु एकः एव अन्तिम हल् वर्णः द्विवारं भवति, नकारः। अन्यत्र सर्वत्र न, कुत्रापि न भवति। अत्र ञकारं क्षम्यतां, तद् शब्दम् एव मम मस्तिष्के स्थापितवान्, परन्तु तर्हि तत् भवता यत् पठितं तत् सम्यक् नास्ति। अत्र झबै इत्येव वक्तव्यं, जबै इति न वक्तव्यम्। आमां धन्यवादः। अस्तु, हरि ओम्। नमस्ते महोदय। नमस्ते। अत्र जयवर्णः अस्ति, तथापि तद् जलवर्णः परिवर्त्यते खलु? आम्, किमर्थम् अत्र साक्षात् भवति, परन्तु अत्र अन्यानि कानिचन कारणानि भवन्ति। अत्र शास्त्रविषयः कश्चन भवति। किमर्थमिति झैवर्णस्य अनुवर्तनम् अग्रे भवति इति कारणम् अस्ति एकम्। तत्र पूर्वसवर्णः इति वाग् एव आगच्छति न? वाग्, आम् आम्, वाग् इति गकारः, तृतीयः गकारः भवति। आम्, अत्र दोषः एव लिखितः, क्षम्यताम् एकवारम्। अस्तु अस्तु अस्तु, तर्हि वयम् अग्रे चरामः। सः उत्तमः प्रश्नः, किमर्थं तत् झै इति भवति, किमर्थं झष् एव तत्र वस्तुतः भवति, किमर्थं झै भवति चेत् तत्र उत्तरम् अग्रिमसूत्रे वर्तते। एकवारं प्रतीक्षां कुर्मः। अस्तु, धन्यवादः। वयं पुनः मिलिष्यामः।